श्री लक्ष्मी नृसिंह ऋन्मोचन स्तोत्रम्। ॐ देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। लक्षम्यलिङ्गितं वामभागं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। अन्त्रमालाधरं शङ्खं गदाचक्रयुधरं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। स्मरणात् सर्वपापघ्नं वरदं मनोवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। सिंहं नादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। प्रह्लादवरदं श्रीशं धनः कोशः परिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। वेदवेदाङ्गं यदन्येषं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। व्याधिदुःखं परिहारं समूलशत्रुनिखण्डनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकर्णनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणी विजयी नित्यं धनं शीघ्रमप्नुयात्। ॐ देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। लक्षम्यलिङ्गितं वामभागं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। अन्त्रमालाधरं शङ्खं गदाचक्रयुधरं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। स्मरणात् सर्वपापघ्नं वरदं मनोवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। सिंहं नादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। प्रह्लादवरदं श्रीशं धनः कोशः परिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। वेदवेदाङ्गं यदन्येषं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। व्याधिदुःखं परिहारं समूलशत्रुनिखण्डनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकर्णनं श्रीनृसिंहं महावीरं नमामि ऋन्मुक्तये। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। यः पठेत् इदं नित्यं
सङ्कटमुक्तये अरुणी विजयी नित्यं धनं शीघ्रमाप्नुयात्। ॐ देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्षम्यलिङ्गितं वामभागं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खं गदाचक्रयुधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं वरदं मनोवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहं नादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं शेषं धनः कोशः परिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदाङ्गं यदन्येषं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। व्याधिदुःखं परिहारं समूलशत्रुनिखण्डनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकर्णनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणी विजयी नित्यं धनं शीघ्रमाप्नुयात्। इति सर्वसिद्धिकरऋणमोचन स्तोत्रं सम्पूर्णम्।